नमस्ते संभाषण संस्कृतं वार्तावाहिनी संस्कृतकार्यक्रमाय स्वागतं सुस्वागतम्। अद्यतन संस्कृतवार्तां संस्कृतेन श्रावयितुं भवतां समीपे उपस्थितः अस्ति डॉक्टर म्यान राघव राजेन्द्र प्रसादः। श्री कोनिकटि बालकिशन् महोदयः नीलोजिपल्ली निवृत्तः तेलुगुभाषा पंडितः अस्ति। अयं महोदयः प्रगतवर्षे अस्माकं श्री राजराजेश्वरी संस्कृत विद्यासंस्थां सन्दर्शितवान् इति तस्याः कलाशालायाः प्रांशुपालः मल्लारेड्डिवर्यः अवदत्। तस्मिन् सन्दर्भे अहम् अत्रैव अधीत्य एताम् एच्.बी. स्थायीं प्राप्तवान् इति तस्मै असूचयत्। अपि च प्रतिवर्षं यावत् विद्यासंस्थायां पठतां छात्राणां विकासाय मम शक्तेः अनुगुणम् आर्थिकं साहाय्यं करिष्यामि इति प्रांशुपालाय वचनं दत्तवान्। तदनुगुणम् अस्मिन् वर्षे 5,000 रूप्यकाणि प्रेषितवान् आसीत्। अतः तस्य नाम्ना प्रतिभावतः छात्रान् उत्तमसंस्कारछात्रान् च दृष्ट्वा तेषाम् आर्थिकस्थितिं च परिशील्य छात्रद्वयं चितवन्तः इति अवदत्। अनुषा BIL ज्वलिता BIL चितयोः एतयोः स्नातकद्वितीयवर्षछात्रयोः एकैकस्य कृते 2,500 रूप्यकाणि पुरस्काररूपेण श्री राजराजेश्वरी संस्कृतकलाशालायाः प्रांशुपालः औलमल्लारेड्डिवर्यः दत्तवान्। अद्यतन संस्कृतवार्ताः अत्रैव समाप्तिं गताः। आगामि नूतनसंस्कृतवार्ताभिः पुनः मेलिष्यामः। तावत्पर्यन्तं सर्वेषां मङ्गलं भवतु। धन्यवादः। नमस्ते।